अभिवादये अहमस्मि गवीषद्विवेदी यत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे आदौ प्रमुखवार्ताः। पेट्रोल डीजल इति शिलातैलयोः विक्रयणे अस्थायिरोधाः समाप्ताः। जुलै मासस्य प्रथमदिनाङ्कात् प्रभावी भवेत् अयमादेशः। इन्धनापूर्तिसमीक्षायाः अनन्तरं केन्द्रप्रशासनेन स्वीकृतः निर्णयः। आधारभूत संरचनाः विकासरूपं नूतनं बलम् आप्नुयुः। केन्द्रीय मन्त्रिमण्डलेन राष्ट्रिय निवेशार्थम् अवसंरचनाकोषार्थं च 30,000 कोटिरूप्यकाणाम् अतिरिक्तनिवेशः अनुमतः। संयुक्तराज्यामेरिकादेशस्य राष्ट्रपतेः डोनाल्ड ट्रम्प इत्यस्य वक्तव्यम्। ईरान देशेन सह तेहरान इत्यत्र भवेत् वार्ता। असौ उक्तवान् ईरान देशस्य परमाणुमुक्तिपरः अस्ति अस्माकम् उद्देश्यम्। अपरत्र ईरान देशेन कीदृश्याः अपि निर्धारितायाः औपचारिकवार्तायाः निराकृतम्। देशस्य अनेकेषु भागेषु तीव्रवृष्टिकारणेन ऋतुविज्ञानविभागेन नारङ्गवर्णीया सञ्चेतना अस्ति प्रकाशिता। पूर्वोत्तरवर्ति राज्येषु प्रशासनं तत्र सञ्चेतितम्। असमारुणाचलप्रदेशौ सर्वाधिकप्रभावितौ। फीफा वर्ल्ड कप इत्याख्यायां प्रतियोगितायाम् ऊहापोह स्थितिः। पैराग्वे दलेन जर्मनी दलं पराजितं। तत्रैव ब्राजील दलेन जापान दलं पराजित्य अन्तिमे षोडशक्रमे समर्जितं स्थानम्। प्रधानमंत्री नरेंद्र मोदी त्रिदिवसीयां सेशेल्स देशस्य यात्रां कृत्वा भारतं सम्प्राप्तः। सेशेल्स राष्ट्रपतेः डॉक्टर पैट्रिक आर्मिनी इत्यस्य निमन्त्रणे आधिकारिकयात्रायां तत्र प्राप्तः प्रधानमन्त्री अनेकेषु कार्यक्रमेषु सहभागितां कृतवान्। प्रधानमन्त्रिणः नरेंद्र मोदिनः एषा सेशेल्स यात्रा अनेकदृशा ऐतिहासिकी अवर्तत। सेशेल्स देशस्य स्वतन्त्रतायाः 50-वर्षपूर्त्यवसरे विशिष्टातिथिरूपेण सम्मिलितस्य प्रधानमन्त्रिणः मोदिनः अभूतपूर्वं स्वागतं तत्र अभवत्। उभाभ्यां नेतृभ्यां देशयोः मिथः रणनीतिकसहभागितावर्धनक्रमे सत्सङ्कल्पः स्वीकृतः। जलवायुपरिवर्तनमारभ्य ब्लू इकोनॉमी, समुद्री सुरक्षा, रक्षा सहयोग, डिजिटल कनेक्टिविटी, विकास सहभागिता इत्येतानि यावत् अनेकेषु महत्त्वपूर्णक्षेत्रेषु भारत सेशेल्स देशयोः मिथः नवाध्यायाः समारब्धाः। प्रधानमन्त्रिणे मोदिने सेशेल्स देशस्य सर्वोच्चसम्माननं प्रदत्तम् इत्यपि अवधानयोग्यम्। राष्ट्रपतिपदासीना द्रौपदी मुर्मुवर्या अद्य प्रभृति द्विदिनात्मकम् आन्ध्रप्रदेशप्रवासं कुर्यात्। प्रवासस्य अवधौ असौ विजयनगरम् इत्यत्र स्थितस्य आन्ध्रप्रदेश केन्द्रीय जनजातीय विश्वविद्यालयस्य प्रथमे दीक्षान्तसमारोहे सम्मिलिता भवेत्। असौ तत्र विद्यार्थिनः अपि सम्बोधयेत्। श्वः अर्थात् जुलै मासस्य प्रथमे दिनाङ्के च राष्ट्रपतिवर्या अनन्तपुरम् इत्यत्र स्थिते आन्ध्रप्रदेश केन्द्रीय विश्वविद्यालयस्य अपि प्रथमे दीक्षान्तसमारोहे सम्मिलिता भवेत्। भारते पेट्रोल डीजल इत्येतयोः शिलातैलयोः प्रयोक्तृभ्यः सुखावहा सूचना प्रकाशं समायाता। अवधातव्यमस्ति यत् पश्चिमैशियाक्षेत्रे जायमानस्य युद्धस्य कारणेन वैश्विकापूर्तिशृङ्खलायाम् अवरोधाः समुत्पन्नाः आसन्। तान् एव अवरोधान् अन्वीक्ष्य भारतप्रशासनेन अस्मिन् मासे इन्धनस्य विक्रये अस्थायी अवरोधः ख्यापितः आसीत्। परञ्च अधुना स्थितेः आकलनस्य अनन्तरं प्रशासनेन ते एव अस्थायीरोधाः समाप्ताः। जुलै मासस्य प्रथमदिनाङ्कात् अयं निर्णयः प्रभावी भवेत्। इन्धनापूर्तिसमीक्षायाः अनन्तरं वस्तुतः केन्द्रप्रशासनेन एषः निर्णयः स्वीकृतः। समस्ते हि देशे आधारभूतावसंरचनायाः विकासार्थम् अथ निजनिवेशस्य संवर्धनार्थं केन्द्रप्रशासनेन महनीयः निर्णयः स्वीकृतः। प्रधानमन्त्रिणः नरेन्द्रमोदिनः अध्यक्षतायां केन्द्रीयमन्त्रिमण्डलेन राष्ट्रियनिवेशावसंरचनाकोषस्य अर्थात् NIIF
इत्येतस्य नवेभ्यः अथ आगामिभ्यः अनुदानराशिभ्यः 30,000,000,000 निवेशाय स्वीकृतिः प्रदत्ता। एतेन सममेव NIIF इत्यस्मिन् भारतप्रशासनस्य आहत्य निवेशप्रतिबद्धता संवर्ध्य 60,000,000,000 समन्विता जाता। राष्ट्रीय निवेशावसंरचनाकोशः एषः भारतप्रशासनसमर्थितः तादृशः निवेशपरः मञ्चः अस्ति, यः हि देशे मार्ग रेल जलपोत स्थानक विमानपत्तन नगरीयविकाससदृशासु बृहत्तमासु परियोजनासु स्वदैशिकम् अथ वैदेशिकं निवेशम् आकर्षयति इति। राष्ट्रपति भवने देशस्य वीरसैनिकानाम् अदम्य साहसाय अथ समर्पणाय समर्पितस्य रक्षालङ्करण समारोहस्य द्वितीयचरणस्य आयोजनम् अभवत्। राष्ट्रपतिपदासीना द्रौपदी मुर्मुवर्या वीरसैनिकेभ्यः विशिष्टसेवापुरस्कारान् प्रदत्तवती। एतस्मिन् अवसरे 56 संख्याकानि अतिविशिष्टसेवापदकानि, 12 संख्याकानि उत्तमयोद्धृसेवापदकानि, 30 संख्याकानि परमविशिष्टसेवापदकानि अथ 7 सर्वोत्तमयोद्धृसेवापदकानि वितीर्णानि। रक्षामन्त्रालयस्य अथ राष्ट्रपति सचिवालयस्य संयुक्त तत्त्वावधाने आयोजिते रक्षालङ्करण समारोहे भारतीयसेनायाः, नौसेनायाः, वायुसेनायाः अथ अन्येषां सुरक्षाबलानां सैनिकेभ्यः तेषां वीरतापूर्णकार्येभ्यः अथ विशिष्टसेवाभ्यः सम्माननं प्रदत्तं गतम्। कार्यक्रमे हि एतस्मिन् देशस्य रक्षामन्त्री राजनाथसिंहः अथ तिसॄणां सेनानां प्रमुखान् समेत्य अन्ये गणमान्याः अपि उपस्थिताः आसन्। उत्तर प्रदेशस्य पीलीभीत जनपदे मुख्यमंत्री योगी आदित्यनाथः बरखेड़ा बीसलपुर विधानसभा क्षेत्रयोः 69,500 कोटि रूप्यक समन्वितानां 66 संख्याकानां विकासपरियोजनानां लोकार्पणम् अथ शिलान्यासं कृतवान्। असौ उक्तवान् यत् आभिः परियोजनाभिः एतयोः क्षेत्रयोः विकासकार्येभ्यः नवगतिं मिलेत्। एतेन साकमेव जनेभ्यः समुचिताः मूलभूताः सुविधाः अपि तत्र प्राप्ताः भवेयुः इति। आज लगभग 600 करोड़ रुपए की परियोजनाओं का सौगात, यहां का उपहार इन दोनों विधानसभा और जनपद को प्राप्त हो रहा है। अपनी विरासत को संरक्षित करने की इच्छा से आए हुए आज से लगभग 56 वर्ष पहले बांग्लादेश से निकाले हुए प्रताड़ित हिंदू, बौद्ध, जैन और सिख को प्रधानमंत्री मोदी जी के विजन के अनुरूप जनपद पीलीभीत में उनको पुनर्वासित करने और नागरिकता प्रदान करने के लिए मैं सभी को भी मैं हृदय से बधाई देता हूं, अपनी शुभकामनाएं देता हूं। दिल्ल्याम् अद्य प्रभृति विशेषगहन मतदातृ पुनरीक्षण अभियानं समारभेत। एतस्य अभियानस्य अन्तर्गतं BLO इत्याख्याः अधिकारिणः प्रतिगृहं गत्वा मतदातॄणां सत्यापनसम्बद्धं कार्यं करिष्यन्ति। दिल्ल्याः मुख्य निर्वाचनाधिकारी अशोक कुमारः एतस्मिन् विषये विज्ञापितवान् यत् जून मासस्य 30 दिनाङ्कतः जुलै मासस्य 29 दिनाङ्कपर्यन्तं तत्सम्बद्धं सत्यापनं भविष्यति। तत्रैव ऑगस्ट मासस्य 5 दिनाङ्के मतदातृसूच्याः प्रारूपगतं प्रपत्रं प्रकाशितं भविष्यति। एतदवसरे निर्वाचनायोगः नागरिकैः सत्यापनाभियाने सहयोगं कर्तुम् अथ मतदातृसूच्यां स्वनाम सुनिश्चेतुम् अनुरोधं कृतवान् इति। राजस्थान हरियाणा राज्ययोः मिथः यमुना जल विभाजनम् अभिलक्ष्य दशकत्रयं यावत् जायमानः गतिरोधः अवसितं गतः। केन्द्रीय गृहमन्त्रिणः अमित शाहस्य उपस्थित्यां नवदिल्ल्याः कर्तव्यभवने उभाभ्यां राज्याभ्यां यमुना जल परियोजना सम्बद्धे सहमतिज्ञापनपत्रे हस्ताक्षरं कृतं गतम्। अस्मिन् अवसरे केन्द्रीय जलशक्तिमन्त्री CR पाटिलः, राजस्थान राज्यस्य मुख्यमन्त्री भजनलाल शर्मा अथ हरियाणा राज्यस्य मुख्यमन्त्री नायब सिंह सैनी इत्येषः च समुपस्थिताः अभवन्।
अवधातव्यमस्ति यत् जलसमस्यायाः समाधानदिशि महत्त्वपूर्णः पदक्षेपः समुत्थापितः एषः। हरियाणा राजस्थान राज्ययोः मध्ये यमुना जलसहमतिपरे हस्ताक्षरावसरे केन्द्रीय गृहमन्त्री अमित शाहः कथितवान् यत् एषा परियोजनायुता सहमतिः जनानाम् अथ पृथिव्याः उपरि पिपासायाः समाधानस्य माध्यमस्वरूपा भवेत् इति। डिजिटल इंडिया मिशन इत्याख्यस्य अभियानस्य अन्तर्गतं स्वास्थ्यक्षेत्रे आङ्किकीयपरिवर्तनाय नवीनां गतिं प्रदातुं केन्द्रीय स्वास्थ्यमन्त्री जेपी नड्डा इत्यसौ नवदिल्ल्याः विज्ञानभवने विविधानां महत्त्वपूर्ण डिजिटल हेल्थ इत्याख्यानां पदक्षेपाणां शुभारम्भं कृतवान्। राष्ट्रियस्वास्थ्यप्राधिकरणस्य अथ राष्ट्रियस्य EHR इत्याख्यस्य मानकसंसाधनकेन्द्रस्य पक्षतः विकसितानाम् एतेषां पदक्षेपाणाम् उद्देश्यं देशे स्वास्थ्यसेवानां सरलीकरणम् अथ स्वास्थ्यगतानां दत्तांशानां सुरक्षिततया आदानप्रदानमिति अस्ति। एतस्मिन् अवसरे स्वास्थ्यमन्त्री जेपी नड्डा इत्यसौ अल्पानां चिकित्साकेन्द्राणां कृते सीडेक् इत्येतेन विकसितस्य ई-सुश्रुत एट क्लिनिक इत्याख्यस्य शुभारम्भम् अकरोत्। एतेन साकमेव आङ्किकीयस्वास्थ्यसेवाभ्यः यूनिफाइड हेल्थ इंटरफेस UHI इत्येतस्यापि शुभारम्भः तत्र जातः। संस्कृतभारती संघटनं देहल्यां 10 दिनात्मकस्य आवासीयस्य सम्भाषण शिबिरस्य तत्र च प्रबोधनवर्गस्य विशेषरूपेण आयोजनम् अकरोत्। गोयला स्थिते शान्तिज्ञानविद्यापीठे सम्पन्नतां गतः एषः वर्गः। एतस्मिन् वर्गे दिल्ल्याः 17 नगरेभ्यः 36 शिक्षार्थिनः संस्कृतसम्भाषणपरं प्रशिक्षणं प्राप्तवन्तः। 10 दिनानि यावत् प्रतिभागिनः संस्कृताभ्यासम् अत्र कृतवन्तः। वर्गस्य समारोपसत्रे च शिक्षार्थिभिः अभ्यस्ताः संस्कृतसंवादाः, लघुनाटिका, अनुभवकथनं, भाषाशिक्षणपद्धतिः इत्येते अंशाः प्रभाविरीत्या प्रदर्शिताः। मुख्यातिथिरूपेण राष्ट्रीय शैक्षिकानुसन्धानपरिषदः संयुक्तनिदेशकः प्रोफेसर प्रकाशचन्द्रः अग्रवालः अथ विशिष्टातिथिरूपेण च राज्य शैक्षिकानुसन्धानपरिषदः निदेशिका डॉक्टर रीता शर्मा तत्र उपस्थितौ आस्ताम्। संस्कृतस्य व्यावहारिकशिक्षायाः माहात्म्यम् अतिथयः तत्र प्रतिपादितवन्तः। तत्रैव मुख्यवक्तृरूपेण संस्कृतभारत्याः उत्तरक्षेत्रस्य संघटनमन्त्री नरेन्द्रकुमारः संस्कृतभाषां भारतीयसंस्कृतेः आधारशिलारूपां विज्ञापितवान्। असौ राष्ट्रियशिक्षानीत्याः अनुरूपम् अस्याः विस्तारार्थम् आवाहनं कृतवान्। ऋतुविज्ञानविभागेन देशस्य अनेकेषु भागेषु तीव्रवृष्टिकारणेन नारङ्गवर्णीया सञ्चेतना प्रकाशिता अस्ति। पूर्वोत्तरवर्तिराज्येषु प्रशासनं सावधानस्थित्यामस्ति। असमारुणाचलप्रदेशौ सर्वाधिक प्रभावितौ स्तः इति ऋतुविज्ञानविभागेन अथ प्रशासनेन विज्ञापितम्। एतत् हि वार्तासंस्करणम् अधुना सम्पद्यते। अभिनवाभिः वार्ताभिः सह पुनः उपस्थास्यामः। तावन्मङ्गलं भूयात्।